महादेवाय त्र्यंबकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। हिरण्यवाहवेदेहान्येदिशान्तपदये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पदये नमो नमः स्वस्तिञ्जराय कृषिमते पतीनां पदये नमो नमो बभृजाय दिव्यादिनेनानां पदये नमो नमो हरिकेशायोपवीरिणे भुक्तानां पदये नमो नमो भवस्य हेते जगतां पदये नमो नमो रुद्रायादताविने क्षेत्राणां पदये नमो नमः सूतायाहन्त्याय वनानां पदये नमो नमो रोहिताय स्वपदये वृक्षाणां पदये नमो नमो मन्त्रिणे वाणिजाय रक्षाणां पदये नमो नमो भुवन्दये वायुस्त्रिताय औषधीनां पदये नमो नमो उच्चैर्घोषाय क्रन्दयते भक्तीनां पदये नमो नमः कृष्णगीताय धावते सत्त्वनां पदये नमः नमः सहमानाय व्याधिनीनां पदये नमो नमः ककुभाय निसङ्गिने स्तेनानां पदये नमो नमो निसङ्गिने युषधिमते तस्करानां पदये नमो नमो वञ्चते परिवञ्चते तायूनां पदये नमो नमो निचेरवे परचरायारण्यानां पदये नमो नमः स्कारिभ्यो जिगामुं सद्भ्यो मृक्षतां पदये नमो नमो शिवभ्यो नचन्तरद्वे प्रकन्तानां पदये नमो नमो उष्णीषिणे गिरिधराय कुलञ्चानां पदये नमो नमः ईशमभ्यो धन्वाभिभ्यश्च वो नमो नमः आदन्वानेभ्यः प्रदुदानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसजद्भ्यश्च वो नमो नमः स्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्यो स्वपतिभ्यश्च वो नमः विविध्यन्तेभ्यश्च वो नमो नमः भुवनाभ्यस्त्रिगं हरिभ्यश्च वो नमो नमो कृत्सेभ्यो कृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो रूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्याक्षुल्लरेभ्यश्च वो नमो नमो रतिभ्यो रतेभ्यश्च वो नमो नमो रतेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः शत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमः दक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलारेभ्यः कर्मारेभ्यश्च वो नमो नमः पुण्येभ्यो निषादेभ्यश्च वो नमो नमः सुकृभ्यो जन्मकृभ्यश्च वो नमो नमो मृगजभ्यः स्वनिभ्यश्च वो नमो नमः स्वभ्यस्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च दिगन्धाय च नमः कपर्दिने च वृद्धकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिजाय च श्रीविष्टाय च नमो मीडुट्टमाय च कुमते च नमो रसाय च वामनाय च नमो बृहते च मरुषीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमो आरवेदाय च नमः शीघ्रियाय च शीघ्राय च नमो ऊर्ध्याय च वस्वन्याय च नमः श्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापकल्पाय च नमो जगन्याय च बुद्ध्याय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो उर्वर्याय च कल्याय च नमः श्लोक्याय चावधान्याय च नमो वन्याय च कक्ष्याय च श्रवाय च प्रतिश्रवाय च नमः आसुसेनाय चासुरताय च नमः शूराय चावभिल्लते च नमो वर्षिणे समरूदिने च नमो बिल्विने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो दृष्टवे च प्रविणाय च नमो दूताय च प्रगिताय च नमो निषङ्गिने चेषु धिमते च नमस्तीक्ष्णे भ्रमे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः नमः काट्याय च नेप्याय च नमः सूत्याय च सरस्याय च नमो राज्याय च वैशन्ताय च नमः गोप्याय च भट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईन्द्रियाय च तप्याय च नमो वाक्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शङ्काय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वताय च दूरे वताय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय
शिवधराय च नमस्तेभ्याय च कुर्याय च नमः पार्याय च आर्याय च नमः प्रकरणाय चोद्धरणाय च नमः आधार्याय च नाट्याय च नमः सत्याय च भेन्याय च नमः श्रीगत्याय च प्रवाक्याय च नमः हिरण्याय च प्रपद्याय च नमः किगं शिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोड्याय च कृत्याय च नमः तर्प्याय च केट्याय च नमः काट्याय च गह्वरेताय च नमो हृदयाय च निवेश्याय च नमः पाकं सव्याय च रजस्याय च नमः शुष्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च सौर्व्याय च नमः पार्श्व्याय च पर्णसद्याय च नमो भगवमानाय च विघ्नते च नमः आयुधते च प्रकृतते च नमो वक्किरिकेभ्यो देवानां हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः द्रावेन्ददत्तो दरिद्रन्नीललोहित येषां पुरुषाणामेषां प्रसूनां मा भेर्मा रोमो येषां किञ्जनाममते शिवा तनो शिवा विश्वाहमेषति शिवा रुद्रस्य मेषति नजानामृतजीवसे रुद्राय नमसे कपर्दिने क्षयशीलाय प्रवरामहे मतिं यदा न समसद्विपते चतुष्पदे विश्वं मुष्टङ्ग्रामे अस्मिन्ननादुरम् रुद्रोतनोमयस्कृति क्षयशीलाय नमसा विधेमते यच्छन्दरो समरायिते पिलादरस्यामरुद्रप्रणीतो मानवमहासमुदमानोर्भगं मानमुख्यन्तमुदमानमुक्षितं मानोपदीः पितरम्मोदमादरं प्रियमानस्तनुको रुद्ररीरिषः वीरान्मानो रुद्रभामिदोपदीरविष्मल्दो नमसा विधेमते आरात्ते गोप्नौतपूर्वशक्ने क्षेत्रीराय नमस्मेते रक्षाजनो अधिजदेव प्रोद्यता च न शर्म यच्छद्विपर्आः निराचरित्रे रुद्रस्तवानो हन्यन्ते अस्मन्निव बन्धुसेनाः अवस्थिरा मगवद्भ्यस्तनुश्रमेध्वस्तोका